अभिवादये अहमस्मि गवीषत् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य रशिया देशस्य यात्रार्थं प्रस्थानं कुर्यात्। षोडशे ब्रिक्स शिखर सम्मेलने कुर्यात् सहभागं। राष्ट्रपतिनं पुतिनम् अपि सम्मिलेत् असौ। महाराष्ट्र अथ झारखंड राज्यस्य द्वितीयचरणाय अद्य प्रकाशिता भवेत् अधिसूचना। कांग्रेस दलेन झारखंड राज्याय प्रथमा सूचिः अस्ति प्रकाशिता। वक्फ विधेयकमालक्ष्य निर्मितायाः संयुक्त संसदीय समितेः अद्य पुनरपि भवेत् उपवेशनम्। ह्यः जाते उपवेशने संशोधनस्वरूपविषये जाता आसीत् चर्चा। प्रवर्धमाने प्रदूषणे दिल्ल्यां राष्ट्रीय राजधानी क्षेत्रे च अद्य प्रभृति ग्रेड 2 इत्येतत् प्रवर्तेत। अनेकस्थलेषु AQI इत्येतस्य स्तरः 300 अंकितः। शीर्षन्यायालयः ऐषमः नीट UG इत्येतत् प्रकरणे आगतं निर्णयम् अद्य समीक्षेत। याचिकायां न्यायालयस्य विगतनिर्णयपरिवर्तनाय याचितमस्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी कजान नगरे आयोजयिष्यमाणे षोडशे ब्रिक्स शिखर सम्मेलने सहभागार्थम् अद्य रशिया देशं प्रति प्रस्थानं कुर्यात्। शिखर सम्मेलनस्य विषयः न्यायपूर्ण वैश्विकविकासः, सुरक्षायै च बहुपक्षवादस्य दृढीकरणम् इति अस्ति। प्रधानमन्त्री तत्र राष्ट्रपतिना व्लादिमीर पुतिन इत्येतेन सह द्विपक्षीयां वार्तां कुर्यात्। तत्र ब्रिक्स समूहस्य नेतृभिः अथ अन्यैः आमन्त्रितैः गणमान्यैः सममपि द्विपक्षीय मन्त्रणां कुर्यात् असौ। ब्रिक्स समूहे 9 सदस्यानां विस्तारस्य अनन्तरम् एतत् प्रथमं शिखर सम्मेलनमस्ति। यद्धि प्रमुख वैश्विक प्रकरणेषु चर्चार्थं नेतृभ्यः एकं महत्त्वपूर्णं मञ्चं प्रदद्यात्। अवधेयं यत् ब्रिक्स शिखर सम्मेलने एतस्मिन् 24 देशानां नेतारः अथ आहत्य 32 देशानां प्रतिनिधिमण्डलानि सहभागितां समाचरेयुः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने नवदिल्ल्यां NDTV वर्ल्ड समिट इत्येतत् सम्मेलनं सम्बोधितवान्। एतस्मिन् कार्यक्रमे प्रधानमन्त्रिणा उक्तं यत् एकस्य दशकस्य उपलब्धीनाम् अनन्तरम् अपि भारतस्य लक्ष्यं बृहत्तरम् अस्ति। वयम् अग्रे सततं वर्धेम। तेनोक्तं यत् महामार्याः काले अन्येभ्यः देशेभ्यः सूच्यौषधप्रदानेन भारतेन स्पष्टीकृतमासीत् यत् भारतं विश्वशान्तेः कल्याणस्य कृते च प्रतिबद्धम् अस्ति। भारतं स्थिरतायाः विकासस्य च सन्देशम् अधिविश्वं स्थापयति इत्यपि असौ प्रकाशितवान्। स्टेबिलिटी, सस्टेनेबिलिटी और सॉल्यूशंस, ये मानवता के बेहतर भविष्य के लिए सबसे जरूरी शर्तें हैं और भारत आज यही प्रयास कर रहा है। इसमें भारत की जनता का एक निष्ठ समर्थन है। 6 दशक में पहली बार देश के लोगों ने किसी सरकार को लगातार तीसरी बार अपना जनादेश दिया है। ये मैसेज स्टेबिलिटी का है। अभी हरियाणा में चुनाव हुए हैं। इन चुनावों में भी भारत की जनता ने स्टेबिलिटी के इस भाव को और मजबूती दी है। प्रधानमंत्री तत्रैव कृत्रिम बुद्धिमत्ता प्रभृति क्षेत्रेषु भारतस्य प्रगतेः उल्लेखं कृतवान्। तेन कथितं यत् अनया कृत्रिम बुद्धिमत्तया भारताय नूतनावसराणां द्वाराणि उद्घाटितानि सन्ति। इसी साल भारत ने इंडिया AI मिशन शुरू किया है। हेल्थ केयर हो, एजुकेशन हो, स्टार्टअप्स हो, भारत हर सेक्टर में AI का उपयोग बढ़ा रहा है। हम दुनिया को भी बेहतर AI सॉल्यूशंस देने में जुटे हैं। वार्ड के स्तर पर भी भारत ने कई सारे इनिशिएटिव लिए हैं। भारत
दूसरे एआई यानी एस्पिरेशनल इंडिया को लेकर भी उतना ही गंभीर है। झारखंड राज्ये विधानसभा निर्वाचनाय सजवं कार्यं प्रवर्तमानमस्ति। झारखंड विधानसभा निर्वाचनाय द्वितीय चरणे 38 आसनेभ्यः निर्वाचनाधिसूचना अद्य प्रकाशिता भवेत्। अधिसूचना प्रकाशनेन सह एव एतेषु आसनेषु नामाङ्कनप्रक्रियापि समारप्स्यते। झारखण्डस्य विभिन्नासनेषु नामाङ्कनाय अस्य मासस्य 29 दिनाङ्कः अन्तिमावधिः अस्ति। 30 दिनाङ्के नामाङ्कनपत्राणां परीक्षणं भवेत्। नवम्बर् मासस्य 20 दिनाङ्के एतेषु आसनेषु मतदानं भविष्यति। ध्येयम् इदं यत् झारखण्डराज्ये 81 संख्याकेषु आसनेषु चरणद्वये मतदानं भविष्यति। झारखण्डे प्रथमचरणस्य मतदानं 43 संख्याकेषु आसनेषु नवम्बर् मासस्य 13 दिनाङ्के भविष्यति। देशस्य राजधानी नवदिल्ली एतेषु दिवसेषु निरन्तरं वायुप्रदूषणमयी अनुभूयते। राजधान्याम् AQI इत्यस्य अर्थात् वायुगुणवत्तासूचकाङ्कस्य स्थितिः अतीव चिन्त्या अस्ति। एतदालक्ष्य अद्य प्रातः 8 वादनात् ग्रेडेड रेस्पॉन्स एक्शन प्लान 2 इति योजनायाः क्रियान्वयनं भवेत्। अस्यां योजनायां राष्ट्रियराजधानीक्षेत्रे प्रतिदिनं मार्गेषु सम्मार्जनस्य अथ जलाक्षेपस्य निर्देशाः प्रदत्ताः। CAQM अर्थात् वायुगुणवत्ता प्रबन्धनायोगेन जनाः प्रार्थिताः यत् ते सार्वजनिकपरिवहनसेवायाः अधिकाधिकं प्रयोगं कुर्युः। ध्येयमिदं यत् प्रदूषणस्य स्थितिः एतादृशी अस्ति यत् नेत्रेषु दाहः, कण्ठवेदना, श्वासप्रश्वासगतः अवरोधः अथ अनेकाः समस्याः जनेषु दृश्यमानाः सन्ति। दिल्ल्यां राष्ट्रियराजधानीक्षेत्रे च सर्वत्र एव नाम आकाशे अपि वायुप्रदूषणस्तरः वर्धमानः परिलक्ष्यते। विशेषज्ञानाम् अनुसारं 200तः उपरि वायुगुणवत्तासूचकाङ्कः क्षतिकारकः मन्यते। वक्फ विधेयकमालक्ष्य निर्मितायाः संयुक्त संसदीय समितेः अद्य पुनरपि उपवेशनं भवेत्। ध्येयमिदं यत् ह्यः जाते उपवेशने संशोधनस्वरूपविषये तत्र चर्चा जाता। सहैव संसदि अतिकोलाहलः अपि अभवत्। विपक्षिदलानां सांसदैः पृष्टं यत् प्रशासनं वक्फ विधेयकम् अभ्युपगमनाय किमर्थं शीघ्रतां करोति। एतदतिरिच्य विभिन्नप्रतिनिधयः वर्तमान वक्फ विधेयकस्य स्वरूपे संशोधनस्य प्रस्तावम् आलक्ष्य समितेः समक्षं स्वविचारान् प्रस्तुतवन्तः। शीर्षन्यायालयः ऐषमः नीट UG इत्येतत् प्रकरणे आगतं निर्णयम् अद्य समीक्षेत। याचिकायां न्यायालयस्य विगतनिर्णयस्य परिवर्तनाय याचितम् अस्ति। गतदिने देशेन आरक्षिस्मृतिदिवसः आचरितः। एतस्मिन् अवसरे प्रधानमन्त्रिणं समेत्य अनेके मन्त्रिणः जनसञ्चारपटलेषु सन्देशान् लिखितवन्तः। केन्द्रीयगृहमन्त्री अमितशाहः एतस्मिन् अवसरे राष्ट्रियारक्षिस्मारके आयोजिते कार्यक्रमे हुतङ्गतेभ्यः श्रद्धाञ्जलिं प्रदत्तवान्। अत्रावसरे तेनोक्तं यत् अस्माकं वीरारक्षिणां प्रयासैः एव कश्मीरे उत्तरपूर्वीयक्षेत्रेषु नक्सलप्रभावितक्षेत्रेषु च पूर्णरूपेण शान्तिं स्थापयितुं वयं सफलाः अभवाम। तेन एतदपि कथितं यत् समाह्वानानि साम्प्रतं यावत् न समाप्तानि। एक दशक के अंदर कश्मीर वामपंथी उग्रवाद और उत्तर पूर्व के ये तीनों क्षेत्र जो अशांति के लिए सालों से हमारे लिए चिंता का विषय बने थे, ये 10 साल में हमारे जवानों के कर्तव्य के चलते, हमारे जवानों के कर्तव्य परायणता के चलते आज हम उसमें करीब करीब संपूर्ण शांति प्रस्तापित करने में सफल हुए हैं। मगर आज मैं ये भी कहना चाहता हूं कि हमारी लड़ाई समाप्त नहीं। देशस्य सेवायां ये वीरारक्षिणः स्वप्राणान् समर्पितवन्तः तेभ्यः श्रद्धाञ्जलिं प्रदानाय असमराज्यस्य राजधान्यां गुवाहाटी इत्यत्र अपि आरक्षिस्मृतिदिवसस्य आयोजनम् अभवत्। अत्रावसरे असमराज्यस्य राज्यपालः लक्ष्मणप्रसादाचार्यः हुतात्मस्मारके पुष्पाञ्जलिम् अर्पितवान् अथ आरक्षिणां बलिदानस्य स्मरणं कृतवान्।
भाजपा इत्येतत् दलस्य नेता संबित पात्रा इत्यसौ उक्तवान् यत् देशस्य विकासाय वयं प्रतिबद्धाः स्मः, अथ च अस्माकं प्रशासनम् अन्त्योदयदर्शनम् अवलम्ब्य अन्तिमायाः व्यक्तेः विकासाय कार्यं सततं करोति। जो स्पीड है, जो स्केल है और जो स्किल है, जिसके साथ यशस्वी प्रधानमंत्री माननीय मोदी जी की सरकार कार्यरत है, सरकार जिसके माध्यम से काम कर रही है, उस स्केल, उस स्पीड और उस स्किल को लगातार अनेक वर्षों से हमारा संगठन भारतीय जनता पार्टी भी मैच कर रहा है। और ये जो संगठन पर्व है, उसका मुख्य उद्देश्य है अंत्योदय के लिए, गरीब व्यक्ति के भलाई के लिए किस प्रकार से संगठन और सरकार कदम से कदम मिला करके, कंधे से कंधा मिला करके गरीब की उन्नति के लिए आगे बढ़ सके। उत्तर प्रदेशस्य बुलंदशहर इत्यत्र सिलिंडर ब्लास्ट इत्येतस्यां दुर्घटनायां 8 जनाः व्रणिताः अभवन्। एषा दुर्घटना सोमवासरे रात्रौ 9 सञ्जाता। जनपदाधिकारी चन्द्रप्रकाशसिंहेन सूचना एषा प्रदत्ता यत् आशापुरी कॉलोनी इत्यस्य सह निवासस्य एकस्मिन् गृहे विस्फोटः अभवत्। गृहस्य 19 निवासिभ्यः 8 जनाः व्रणिताः, येषाम् उपचारप्रक्रिया चिकित्सालये प्रवर्तमाना अस्ति। विदेशमन्त्री एस जयशंकरः ऑस्ट्रेलिया जर्मनी देशयोः सांसदैः सह सोमवासरे नवदिल्ल्याम् अमिलत्। असौ एक्स इति जनसञ्चारपटले अलिखत्, दिल्ल्याम् ऑस्ट्रेलिया जर्मनी देशयोः सांसदैः सह सम्भाष्य प्रसन्नः अस्मि। वयं FDI, प्रविधि आपूर्तिशृङ्खला, समुद्रसुरक्षा, इण्डो पेसिफिक् अथ यूक्रेन् इत्येतेषु प्रकरणेषु विचारान् विनिमयीकृतवन्तः। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः सिंगापुर देशस्य 7 दिवसीय यात्रायाम् अस्ति। ह्यः सः सिंगापुर देशस्य प्रधानमन्त्रिणा लॉरेंस वोंग इत्येतेन सह मेलनं कृतवान्। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः प्रतिभा संसाधन विपणि इत्येतेषां प्रमुखस्तम्भानां माध्यमेन उभयोः देशयोः सहभागितां सुदृढीकर्तुं बलं प्रदत्तवान्। तेन उक्तं यत् भारतदेशः सिंगापुरदेशं शिक्षा, प्रविधि, नवाचार प्रभृति क्षेत्रेषु विश्वसनीय सहभागी रूपेण पश्यति। तेन इदमपि कथितं यत् प्रधानमंत्री नरेन्द्र मोदी, प्रधानमंत्री लॉरेंस वोंग इत्येषः च महत्वपूर्णक्षेत्रेषु भारत-सिंगापुरयोः सहयोगं व्यापकसहभागितायाः रूपेण वर्धयितुम् एकस्याः महत्वपूर्णरूपरेखायाः निर्माणं कृतवन्तौ। ध्येयमिदं यत् शिक्षामन्त्रिणः यात्रायाः उद्देश्यम् उभयोः देशयोः शैक्षिकक्षेत्रेषु सहयोगवर्धनम् अस्ति इति। विश्वस्य अनेकैः देशैः भारतस्य UPI इत्येतत् एकीकृतवित्तव्यवहारमाध्यमं स्वीकृतम्। एतस्मिन् क्रमे साम्प्रतं मालदीव देशेन अपि अस्यां दिशायां पदक्षेपः आचरितः। मालदीव देशस्य राष्ट्रपतिः मोहम्मद मुइज़्ज़ु इत्येषः UPI इत्येतत् एकीकृतवित्तव्यवहारमाध्यमम् आरब्धं कर्तुं समवायानाम् एकस्य सङ्घटनस्य स्थापनायै निर्णयं कृतवान्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।